अथ श्री दत्तात्रेय वज्रकवच प्रारंभः। श्री गणेशाय नमः। श्री दत्तात्रेयाय नमः। ऋषय उच्युः कथं संकल्पसिद्धि स्याद्वेदव्यास कलौ युगे धर्मार्थकाममोक्षाणां साधनं किमुदाहृतम्। व्यास उवाच शृण्वन्तु ऋषयः सर्वे शीघ्रं सङ्कल्पसाधनं सकृदुच्चारमात्रेण भोगमोक्षप्रदायकम् गौरीशृङ्गे हिमवतः कल्पवृक्षोपशोभितं दीप्ते दिव्यमहारत्न हेममण्डपमध्यगम् रत्नसिंहासनासीनं प्रसन्नं परमेश्वरं मन्दस्मितमुखाम्भोजं शङ्करं प्राह पार्वती। श्रीदेव्युवाच देवदेव महादेव लोकशङ्कर शङ्कर मन्त्रजालानि सर्वाणि यन्त्रजालानि कृत्स्नशः तन्त्रजालान्यनेकानि मया त्वत्तः श्रुतानि वै इदानीं द्रष्टुमिच्छामि विशेषेण महीतलम् इत्युदीरितमाकर्ण्य पार्वत्या परमेश्वरः करेणामृज्य सन्तोषात् पार्वतीं प्रत्यभाषत मयेदानीं त्वया सार्धं वृषम् आरुह्य गम्यते इत्युक्त्वा वृषमारुह्य पार्वत्या सह शङ्करः ययौ भूमण्डलं द्रष्टुं गौर्याः चित्राणि दर्शयन् क्वचित् विन्ध्याचलप्रान्ते महारण्ये सुदुर्गमे तत्र व्याहर्तुमायान्तं भिल्लं परशुधारिणं वर्ध्यमानं महाव्याघ्रं नखद्रष्टाभिरावृतम् अतीव चित्रचारित्र्यं वज्रकाय समायुतम् अप्रयन्तमनायासम् अखिन्नं सुखमास्थितम् पलायन्तं मृगं पश्चात् व्याघ्रो भित्त्या पलायितः एतद् आश्चर्यमालोक्य पार्वती प्राह शङ्करम्। श्रीपार्वत्युवाच किमाश्चर्यम् अग्रे शम्भो निरीक्षताम् इत्युक्तः स ततः शम्भु दृष्ट्वा प्राह पुराणवित्। श्रीशङ्कर उवाच गौरि वक्ष्यामि ते चित्रम् अवाङ्गमानसगोचरम् अदृष्टपूर्वमस्माभिर्नास्ति किञ्चिन्न कुत्रचित् मया सम्यक् समासेन वक्ष्यते शृणु पार्वती अयं दूरश्रवा नाम भिल्लः परमधार्मिकः समित्कुशप्रसूनानि कन्दमूलफलादिकम् प्रत्यहं विपिनं गत्वा समादाय प्रयासतः प्रिये पूर्वमुनीन्द्रेभ्यः प्रयच्छति न वाञ्छति तेऽपि तस्मिन्नपि दयां कुर्वते सर्वमौनिनः दलादनो महायोगी वसन्नेव निजाश्रमे कदाचित् स्मरत्सिद्धं दत्तात्रेयं दिगम्बरं दत्तात्रेयः स्मृतुर्गामि चेतिहासं परीक्षितुं तत्क्षणात् सोऽपि योगीन्द्रो दत्तात्रेय उपस्थितः तद्दृष्ट्वाश्चर्यतोषाभ्यां दलादलमहामुनिः सम्पूजाग्रे निषीदन्तं दत्तात्रेयम् उवाच तं मयोपहूतः सम्प्राप्तो दत्तात्रेय महामुने स्मतुर्गामी त्वमित्येतत् किं वदन्ति परीक्षितुम् मयाद्य संस्मृतोऽसि त्वमपराधं क्षमस्व मे दत्तात्रेयो मुनिं प्राह मम प्रकृतिरीदृशी अभक्त्या वा सुभक्त्या वा यस्मरेन्मामनन्यधिः तदानीं तमुपागत्य ददामि तदभीप्सितं दत्तात्रेयो मुनिं प्राह दलादलमुनीश्वरम् यदिष्टं तद्वृष्णीष्व त्वं
प्राप्तोऽहं त्वया स्मृतः दत्तात्रेयं मुनिः प्राह मया किमपि नोच्यते त्वच्चित्ते यत्सितं तन्मे प्रयच्छ मुनिपुङ्गव श्रीदत्तात्रेय उवाच ममास्ति वज्रकवचं गृहाण्येतद्वदन्मुनिं तथेत्यङ्गीकृतवते दलादनमुनये मुनिः स्ववज्रकवचं प्राह ऋषिश्छन्दः पुरःसरं न्यासं ध्यानं फलं तत्र प्रयोजनमशेषतः अस्य श्रीदत्तात्रेय वज्रकवचस्तोत्रमन्त्रस्य किरातरूपी महारुद्र ऋषिः अनुष्ठुप् छन्दः श्रीदत्तात्रेयो देवता द्रां बीजम् आं शक्तिः क्रौं कीलकम् ॐ आम् आत्मने नमः ॐ द्रीं मनसे नमः ॐ आं द्रीं श्रीं सौं ॐ क्लां क्लीं क्लूं क्लैं क्लौं क्लः श्रीदत्तात्रेयप्रसादसिद्ध्यर्थे जपे विनियोगः अथ करन्यासः ॐ द्रां अङ्गुष्ठाभ्यां नमः ॐ द्रीं तर्जनीभ्यां नमः ॐ द्रूं मध्यमाभ्यां नमः ॐ द्रैं अनामिकाभ्यां नमः ॐ द्रौं कनिष्ठिकाभ्यां नमः ॐ द्रः करतलकरपृष्ठाभ्यां नमः अथ हृदयादिन्यासः ॐ द्रां हृदयाय नमः ॐ द्रीं शिरसे स्वाहा ॐ द्रूं शिखायै वषट् ॐ द्रैं कवचाय हुम् ॐ द्रौं नेत्रत्रयाय वौषट् ॐ द्रः अस्त्राय पट् ॐ भूर्भुवः स्वरोमिति दिग्बन्धः